भाले वालविधुर्गले च गरलम् यस्योरसि व्यालराट् सोऽयं भूति विभूषणः सुरवरः सर्वाधिपः सर्वदा सर्वगतः शिवः शशिनिभः श्रीशङ्करः पातु मां श्रीशङ्करः पातु मां लोकाभिरामं रणरङ्गधीरं राजीवनेत्रं रघुवंशनाथं कारुण्यरूपं करुणाकरन्तं श्रीरामचन्द्रं शरणं प्रपद्ये उल्लङ्घ्य सिन्धोः सलिलं यशोकवहनीं जनकात्मजायाः आदाय तेनैव ददाह लङ्कां नमामि त्वं प्राञ्जलिराञ्जनेयं सशङ्खचक्रां सकिरीटकुण्डलं सपीतवस्त्रं सरसीरुहेक्षणं सलकौस्तुभश्रियं नमामि विष्णुं शिरसा चतुर्भुजं हे राम पुरुषोत्तम नरहरे नारायण केशव गोविन्द गरुडध्वजा गुणनिधे दामोदर माधवा हे कृष्ण कमलापते यदुपते सीतापते श्रीपते वैकुण्ठाधिपते चराचरपते लक्ष्मीपते पाहि मां सानन्दमानन्दवने वसन्तम् आनन्दकन्दं मृतपाववृन्दं वाराणसीनाथमनाथनाथं श्रीविश्वनाथं शरणं प्रपद्ये करारविन्दे न पदारविन्दं मुखारविन्दे विनिवेशयन्तं वटस्य पत्रस्य पुटे शयानं बालं मुकुन्दं मनसा स्मरामि।